ॐ तत्त्वाजामि ब्रह्मणा वन्दमानस्तदा शास्त्रे जजमानो हविर्भिः अहेडमानो वरुणे हवोद्युरुषगुं समान आयुः प्रमोखीः। अद्यतनीयः पाठः मीमांसा विषये वर्तते। छात्राणां कृते अर्थसंग्रहः शास्त्रीकक्षायां तथा च आचार्यजैमिनीय न्यायमाला इति मीमांसायाः प्रतिनिधिग्रन्थः वर्तते। प्रायेण मीमांसायाः अध्ययनस्य अध्यापनस्य च परम्परा निरस्ता एव न दृश्यते क्वापि, यतो हि मीमांसायाः यः विषयः प्रतिपादितः वर्तते तस्य समग्रस्य विषयस्य अनुष्ठानं न क्वापि दृश्यते। केचन एव विरलाः अनुष्ठानकर्तारः अग्निहोत्रिणः विद्यन्ते, ये साधयन्ति, ये कुर्वन्ति। तथापि मीमांसा विषये किञ्चित् ब्रवीमि। पूजित वेदवचनं मीमांसा, पूजित वेदवचनं मीमांसा इति श्रूयते। मीमांसा शब्दः पूजितः, पूजित विचारार्थी प्रसिद्धः। पूजित वेदवचनं मीमांसा यत् प्रोक्तं मान पूजायां मांग माने पूजार्थे मानार्थे च धातुद्वयं वर्तते। तत्र मांग इत्यस्य अनुबन्धस्य धातोरणान्तत्वं निपात्य अनिच्छार्थे सन प्रत्यये अभ्यासस्य च दीर्घे मीमांसा शब्दः निष्पद्यते। अत्र मीमांसा शब्दः कथं पूजार्थे वर्तते? प्रसिद्धिबलात् पूजित विचारार्थत्वम् इति कल्पतरुकाराः वदन्ति। प्रसिद्धत्वात्, यतो हि मीमांसायां यस्य वाक्यस्य विचारः भवति तद्वाक्यं वर्तते वेदवाक्यं, ब्राह्मणवाक्यं, विधिवाक्यं, अर्थवादवाक्यं। एतानि बहुविधानि वाक्यानि ब्राह्मणग्रन्थे, उपनिषदि तथा च आरण्यके विद्यन्ते। एतेषां वाक्यानाम् अत्र प्रमाणत्वेन उपन्यासः भवति। अतः इदानीं विचार्यते मीमांसायाम् अस्य मीमांसाशास्त्रस्य प्रवर्तकः भगवान् जैमिनिः। आचार्य जैमिनिः, भगवान् जैमिनिः सूत्रग्रन्थं लिलेख। तत्र ग्रन्थमध्ये 12 अध्यायाः विद्यन्ते। 12 अध्यायेषु विभक्तं मीमांसाशास्त्रं सूत्रात्मकं विद्यते। अनेके भाष्यकाराः मीमांसायाः सन्ति। प्रामुख्येन शबरस्वामिनः गणना भवति। तस्मात् मीमांसाशास्त्रं, मीमांसायाः आद्यं सूत्रं वर्तते अथातो धर्मजिज्ञासा। अत्र धर्मस्य जिज्ञासा भवति। धर्मः एव जिज्ञास्यः वर्तते। धर्म धर्म वेद बोधितिष्ठ साधनता को धर्म।
यागादिरेव धर्मः इति अर्थसंग्रहकारः अस्मिन् द्वादशाध्यायाः सन्ति। द्वादशसु अध्यायेषु केषां विषयाणां निरूपणं भवति। प्रामुख्येन द्वादशलक्षणी इति अध्यायवाचकः पर्यायः इति श्रूयते। तत्र द्वादश अध्यायानां पृथक पृथक विषयाः कल्पिताः विद्यन्ते, यथा प्रमाण भेद शेष प्रयुक्ति क्रमाधिकार सामान्यातिदेश विशेषातिदेश ऊहः बाधः तंत्रं प्रसंगाख्यानि प्रमाणादयः प्रसंगान्ता द्वादश विषयाः पदार्थाः मीमांसायाः विद्यन्ते। अध्यायानां विषयाः एतेषां विषयाणां समग्रतया अध्ययनं न भवति। यतोहि आचार्यकक्षायामपि त्रयः अध्यायाः तो विद्यन्ते। येषु त्रिषु अध्यायेषु प्रमाणं भेदः शेषश्च। एतेषां त्रयाणां विषयाणाम् अध्यापनं वक्तुं शक्यते भवति। छात्राः पठन्ति न वा पठन्ति इति तु अन्यः विषयः, परन्तु त्रयः अध्यायाः यत्र त्रिषु अध्यायेषु प्रमाण भेद शेष, प्रमाणं प्रथमाध्याये, द्वितीये भेदः, तृतीये शेषश्च वर्तते। अत्र प्रामुख्येन इदम् अवगन्तव्यं यद् अध्यायेषु जैमिनीय न्यायमालायां किंवा क्वापि सूत्रग्रन्थेपि अध्यायमध्ये अधिकरणं वर्तते। एकैकम् अधिकरणं विशिष्टं भवति, यत्र एकस्य विषयस्य पञ्चभिः प्रकारैः निरूपणं क्रियते। कश्चित् वदति अथातो धर्म जिज्ञासा सूत्रमाद्यमिदं कृतं धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनम्। धर्माख्यं विषयं वक्तुं मीमांसायाः प्रयोजनं। मीमांसा शास्त्रस्य समग्रं सम्पूर्णं कृत्स्नं प्रयोजनं वर्तते धर्मविचारः। यद्यपि अनेके विषयाः द्वादश अध्यायानां निरूपिताः, तथापि सर्वत्र धर्मः एव विचारणीयः वर्तते प्रकारान्तरेण। तस्मात् अधिकरणस्य चर्चा भवति। कथं शास्त्रं नाम प्रवृत्तिर्वा निवृत्तिर्वा नित्येन कृतकेन वा शासनाद्दंशनाच्चैव शास्त्रम् इत्यभिधीयते। शास्त्रमीमांसा शास्त्रं भवति। तस्मात् अत्र पञ्चभिः प्रकारैः यन्मया प्रोक्तं पञ्चभिः प्रकारैः मीमांसायाः पठनं भवति। के ते पञ्च प्रकाराः विद्यन्ते। चतुर्दश विद्यानां मध्ये मीमांसायाः ग्रहणं विद्यते। ताः चतुर्दश विद्याः सन्ति पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः। वेदास्थानानि विद्यानां धर्मस्य च चतुर्दश। मीमांसा वेदवाक्यविचारः इत्यर्थः। तत्र बहुत्र ब्राह्मणग्रन्थे मीमांसन्ते ब्रह्मवादिनः, तथा च
तो उपनिषदि अपि एतद् वर्तते मीमांसन्ते ब्रह्मवादिनः। विषयः यद् पंचभिः प्रकारैः कथम अध्ययनं भवति। विषयः विषयश्चैव पूर्वपक्षस्तथोत्तरं निर्णयश्चेति पंचांगम शास्त्रे अधिकरणं स्मृतम्। पंचभिः प्रकारे किं तद् विषयः सब्जेक्ट इति वक्तुं शक्यते। कः विषयः अत्र पठितव्यः वर्तते। विषयः पुनः विषयः तालव्यसकारयुतः विषयः संदेहः तत्र शंका कर्तव्या। पूर्वपक्षस्थापनीयः प्रश्नत्वेन प्राश्निकत्वेन प्राश्निकस्य यथा भाषा भवति तद्वदेव पूर्वपक्षस्य अवतरणं प्रामुख्येन उत्तरपक्षः तदनु उत्तरपक्षः तथाश्च पूर्वपक्षस्तथोत्तरं निर्णयश्चेति निर्णयः अन्ते सारसिद्धान्तः इति पंचभिः प्रकारैः अध्ययनं भवति। प्रामुख्येन इदम् अवगन्तव्यं यत् प्रथमेऽध्याये विधिः अर्थवादः मंत्रः स्मृतिः नामधेयः इति विषयः पठ्यते। एतेषां प्रामाणिकता कथं भवति प्रमाणभूताः कथं विद्यन्ते। प्रथमे पादे विधिः प्रामाण्यं द्वितीये अर्थवादस्य मंत्राणां प्रामाण्यं तृतीय पादे मन्वादि स्मृतीनां प्रमाणं चतुर्थे च नामधेयः इति प्रमाणं विद्यते। द्वितीये अध्याये उपोदघातः कर्मभेदः कर्मभेदस्य प्रामाण्यं तथा च अपवादः प्रयोगभेदः इति श्रूयते। तृतीये अध्याये श्रुतिलिंग वाक्य प्रगणस्थान समाख्याभेदेन सत्प्रमाणानां विवरणं विचारः तत्र कृतः। तथा च चतुर्थे प्रधान कर्मणां प्रयोजकता कथं भवति। यथा आमिक्षा तप्ते पयसि दध्यानयति तप्ते पयसि दध्यानयति दध्यानयने तस्य पैसा भागद्वयं भवति। एकत्र कठोरभागः अपरत्र च द्रव्यभागः। अनेन प्रकारेण तप्ते पयसि दध्यानयति तत्र प्रधान कर्म किं वर्तते अप्रधान गौण कर्म किं वर्तते। यथा वत्सापाकर्णं शाखाच्छेदः शाखाच्छेदस्य प्रयोजकः। अनेन प्रकारेण पंचमे अध्याये श्रुत्यादीनां क्रमः विभिन्नानां क्रमः कर्मणां क्रमः कथं यतो हि क्रमेण यदि अनुष्ठाने भेदो भवति चेत् तत्र क्लेशः उपजायते। वृद्धिः अवृद्धिः श्रुतिः प्राबल्यं कथं वर्तते दौर्बल्यं कस्य भविष्यति इति। षष्ठे अध्याये यज्ञस्य अधिकारिणः के नियमाः द्रव्याणां विनिर्णयः द्रव्य अप्राप्तौ द्रव्यालाभे प्रतिनिधि द्रव्यः तथा च द्रव्यलोपे प्रायश्चित्तं सत्रकर्म तथा च अग्निहोत्रस्य वर्णनमपि प्राप्यते। सप्तमे वैदिक वाक्यानां कथम अनुष्ठानं भवति कथम केन प्रकारेण ज्ञानं भवति। कस्यापि
अतिदेशेन कथम अनुष्ठानं भवति। द्वितीय पादे पृथक् चिन्तनं वर्तते। अग्निहोत्र कर्मणां नामकरणं कथं क्रियते। अष्टमे अध्याये तो लिंगम नाम सामर्थ्यम अतिदेशेन तथा च स्पष्टलिंगेन कथम अतिदेशः भवति, अस्पष्टलिंगेन कथम भवति। नवमे अध्याये मंत्रे समागताः द्रव्य देवता विषयकाः विषयाः तत्र निरूप्यन्ते। दशमे अध्याये बाधः निषेधः, यतो हि निषेधः अपि कर्तव्यः, विधिः निषेधश्च। अर्थवादे किं भवति। प्राशस्त्य निंदांत परम वाक्यम अर्थवादः, विधेः प्राशस्त्यम तथा च इदं कर्तव्यं न वा कर्तव्यं, कथम न कर्तव्यं निषेधः अपि। बर्हिषि रजतं न देयं, निषेधः यथा श्रूयते कथम न देयं। तत्र अर्थवाद माध्यमेन तस्य चिन्तनं भवति। तथा च द्वारभेदः, वितुषीकरणं धान्यस्य, धान्यानां वितुषीकरणं कथं भवति। अवहननेन नखविदलनेन वा कः नियमः तत्र। एकादशे तंत्रेण अनुष्ठानम् आवापः तंत्रस्य विस्तारः अनेके विषयाः। द्वादशे प्रसंगः, मुख्य उद्देश्येन यत् कर्म क्रियते प्रसंगतः तस्य विचारः। साधारणस्य धर्मस्य निर्णयः, समुच्चयः विकल्पश्च। यथा द्वादशं देयम्, अष्टौ देयाः, अनेके दक्षिणायाम् अनेके विकल्पपक्षाः श्रूयन्ति। तत्र भवति प्रश्नः यत् समुच्चयः विकल्पो वा। यत् अनेके पक्षाः ये उद्धृताः तेषां सर्वेषां समुच्चयेन अथवा अनुष्ठानमध्ये एकस्य कर्मणः कृते अनेके मंत्राः पठिताः, तत्र विकल्पः समुच्चयो वा कथम अनुष्ठानं भवति इति प्रसंगः। एवं प्रकारेण मीमांसा शास्त्रस्य विषयः 12 अध्यायैः निरूपितः वर्तते। छात्राणां कर्तव्यं भवति यत् अस्य निरूपणं कथं भवेत्, परीक्षायाम् अस्य लेखनं कथं स्यात् इति प्रामुख्येन विचारः भवेत्। यतो हि मीमांसायाः विषयः छात्राणां कृते तो क्लेशावहः भवति। अध्ययनस्य व्यवस्थायाः अभावत्वात् लोके अस्य विषयस्य प्रचाराभावः वर्तते। न श्रूयते क्वापि कुत्रापि मीमांसायाः प्रसंगः। तस्मात् छात्राणाम् उपकाराय एषः सामान्यः प्रयासः विहितः। प्रामुख्येन जेमिनियन न्यायमालायां प्रश्नः आगच्छति एकैकस्य अधिकरणस्य विषये। यत् धर्माधिकरणं भवति, नामधेय विषये वर्तते, स्मृत्याधिकरणं वर्तते, कथम स्मृति प्रमाणम, होलादौ विषये कथम प्रमाणम,
तथा च म्लेच्छानां विषयः शब्दः अस्माकं प्रमाणं भवति न वा भवति इति अधिकरणेन एतेषां विज्ञापनं क्रियते। मंत्रलिंगाधिकरणं यथा वर्तते मंत्रारूपप्रथस्वेति किमद्दिष्टैकहेतवः यागे सूतपुरोडाशप्रथनादिश्च भाषकाः ब्राह्मणेनापि तद्भानान् मंत्राः पुण्यैकहेतवः न तद्भानस्य दिष्टत्वात् अदृष्टं वरम् अदिष्टतः मंत्रब्राह्मणयोर्यद्वा कलहो विनियोजने न मंत्रलिंग सिद्धार्थम अनुवक्तितरद्यतः। तो कारिकाः विद्यन्ते, कारिका माध्यमेन यदि छात्राः कारिकायाः अध्ययनं स्मरणं न कुर्वन्ति तर्हि क्लेशः वर्धत एव। जब मंत्रलिंगाधिकरणे कथम मंत्रस्य पक्षः संकलितः ग्रंथकारेण यत् मंत्रारूपप्रथस्वेति किमद्दिष्टैकहेतवः यत् मंत्राः विद्यन्ते ये ते मंत्राः अदृष्टपुण्यहेतवः कारकाः विद्यन्ते अथवा लौकिकस्य अथवा प्रत्यक्षस्य प्रमाणस्य कृते वर्तते चिंता तेषामपि अनर्थक्यम् आसक्यं स्वाध्याय विधिना एव मंत्रस्य तथा च ब्राह्मण भागस्य अध्ययनं भवति। मंत्रारूपप्रथस्वेति किमद्दिष्टैकहेतवः अदृष्ट परोक्षस्य कृते विद्यन्ते ते मंत्राः यागे सूतपुरोडाश प्रथनादेश भाषका अथवा तत्र मंत्रेणैव कर्तव्यं कार्यं मंत्रबलादेव अनुष्ठानस्य प्रक्रिया प्रचलति। ब्राह्मणेनापि तद्भाना मंत्रः पुण्यैकहेतवः। पूर्वपक्षस्य कथनं ब्राह्मणेनापि ब्राह्मणग्रन्थेन विधिवाक्येनापि तद्ज्ञानं कर्तुं शक्यते तस्मात् मंत्राः पुण्यजनकाः विद्यन्ते न तद्भानस्य दिष्टत्वात् दृष्टं वरम् अदिष्टतः। दृष्टं फलं मंत्र दृष्टं फलं यद्वर्तते त अदृष्टफलकात् दृष्टं फलं प्रत्यक्षं फलं साक्षात् फलं विशिष्टं भवति। तस्मात् मंत्र ब्राह्मणयोर्यद्वा कलहो विनियोजने यदि मंत्र ब्राह्मणयोर्मध्ये कलह भवति कलह नाम किं भेदो भवति न मंत्रलिंग सिद्धार्थम अनुवक्तितरद्यतः तत्र कथं भविष्यति केन प्रकारेण तत्र कार्यं स्यात्। तस्मात् अदिष्टार्थाः मंत्राः पूर्वपक्षस्य तथा च शास्त्रादि उत्पत्ति तरतः परिसंख्या क्लेशः यस्य दृष्टं न लभ्येत स्यात् तस्य अदिष्टकल्पना जस्य शास्त्रकारस्य उक्तिः वर्तते युक्तिः वर्तते यस्य दृष्टं न लभ्येत दृष्टं फलं यस्य न लभ्येत स्यात् तस्य अदिष्टकल्पना विधेया अनुष्ठेय स्मृतेश्चेह मंत्रोच्चारणम अर्थवत्। अत्र अर्थवत् प्रयोजनवत् मंत्रोच्चारणं वर्तते। मंत्रः प्रयोजन सिद्धये वर्तते। मंत्रस्य उच्चारणं दिष्टफलकाय अस्ति। यस्य दिष्टं न लभ्येत स्यात् तस्य दिष्टकल्पना अनुष्ठेय स्मृतेश्चेह मंत्रोच्चारणमर्थवत्। स्मरणं च प्रयोगार्थं प्रयोगाच्च फलोदयः। स्मरणं कथं मंत्रेण स्मरणं कर्तव्यं प्रयोग सिद्ध्यर्थम् अनुष्ठान सिद्ध्यर्थम् अनुष्ठानस्य द्रव्य देवताया स्मरणं
मंत्रमाध्यमेनैव भवति तस्मात् सिद्ध्यर्थ एवं दृष्टार्थ लाभान न अदृष्ट परिकल्पना न विधेया यस्तु मंत्रे नैव स्मर्तव्यम इति नियमः। तस्मात् अनेन प्रकारेण छात्राणां कृते भवति प्रसंगः। तस्मात् छात्रैः अवश्यमेव अध्ययनं कर्तव्यम्। ओम नमः शंभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ओम विष्णवे नमः ओम विष्णवे नमः ओम विष्णवे नमः।